मस्मद्गुरुभ्यो श्रीशैलेशतया पार्थीभक्त्यागुणार्णवतीन्द्रप्लवनं वन्दे रं दामादरं लक्ष्मीनाथसमारम्भां नाथयां न मध्यमाम् अस्मदागमायिन्दां वन्दे गुरुपरम्परां यो नित्यमच्युतपदाम्भुजग्मरुग्मा यामो हतस्ततितरा नितृणाय मेने अस्मद्गुरोर्भगवतोऽस्य दैगदन्दोः रामानुजश्चरणौ शरणं प्रपद्ये मातापिता यदयस्तनया विभूतिः सर्वं यदैव नियमेन मदन् भजानाम् आद्यश्चनः कुलपदेर्वकुलाभिरामं श्रीमद्पदङ्घ्रियुगलं प्रणमामिमूर्ध्ना भूतं सरश्च महदाः भयभट्टनाथ श्रीभक्तिसारकुलशेखरदूगिवाहान् भक्ता घ्रिजनुपर काल जींद्रिश्र श्रीमत्पराकुश मुनि प्रणदस्मेंनंदम दर्मलस्फटि आधारम सर्विद्याजग्रीव स्महे ज्ञाननंदम दर्मलस्फटि आधारम सर्विद्याजग्रीव स्मह स्वतः सिद्धम शुद्धस्फटिकमूद प्रतिम सुधा सद्रीची ज्युतिरवदा तुघवनम्त अहता हलहल हताशीषा वज भय वदनमीडीमेम सहारपमृद धाम चतुषा दयः प्रत्यो हानां लहरिविदतिर्बोधजलथेः कदा दर्भक्षुभ्यस्कदककुलकोलाहलभवम् दर हरद्वन्द्वान्तं हयवदन हेशाहलहलः काचीसन्ध्या काचिदन्तर्निशायाः प्रज्ञादृष्टिरञ्जनश्रीरपूर्वा त्रीवेदान् धातुमेवादिवक्त्रा वागीसाख्या वासुदेवस्य मूर्तिः विशुद्धविज्ञानखलस्वरूपं विज्ञानविश्रानबग्धदीक्षं दयानिधिं देहभृदां शरण्यं देवं हयग्रीवमहं प्रपद्ये अपौरुषेयैरविवाक्प्रपञ्चैः अद्यापि ते भूतिमदृष्टपारा भवन्नहं मुग्धयि दिक्वयैव कारुण्यतो नादकदाक्षणीयः दाक्षिण्यनं या गिरिशस्य मूर्तिः देवी सरोजासनधर्मपत्नी यासादयोऽपि व्यपदेशस्य वाचः स्फुरन्ति सर्वे नवशक्तिदेशैः मन्दोपविश्यन्नियदं विरिञ्चो वाचान्निधे पञ्चितभागदेयः दैत्यापणैताञ्जयैव भूयोऽपि यद्यापयिष्यो निगमान्न चेत्त्वं वितर्कडोलां यवधूय सत्त्वे बृहस्पतिं वर्धयते तत्वं तेनेव दयवत्र दधीश्वराणां मन्मृष्टडोलायिमाधिराज्यम् अग्नो समेर्धार्चित सप्तदन्तोः आतस्थिवान् मन्त्रमयं शरीरम् अखण्डसारैः मविषाप्रदानैः आप्याजनं व्योम सदां विधत्से प्रतिभाति तत्त्वं या मूलमान्नायमः ध्रुमानां तन्त्वेन जानन्ति विशुद्धतत्त्वाः त्वामक्षरामक्षरमातृगान्ते अव्याकृताद्व्याकृतवानशत्वं नामानि रूपाणि दयानि पूर्वन् शंसन्ति तेषां च रमां प्रतिष्ठां वागीश्वरत्वां ददुभग्नवादः मुग्धेन्दुनिश्यन्तविलोभनीयां मूर्तिं दवानन्दसुधा प्रसूतिं भावयन्तो वेलामुदारामिव दुःखसन्तोः मनोगतं पश्यति यः सदा मनीषिणां स्वयं पुरो भावविवादभाजः किं कुर्वते कस्य गिरो यथार्हम् अभिक्षणार्थं कलयन्ति ये त्वाम् आप्लाभयन्तं विशदैः मयूखैः वाचां प्रवाहैः अनिवारितैस्ते मन्दयितुं क्षमन्ते स्वामिन् भवध्यानसुधाभिषेकात् वहन्ति धन्याः कुलकानुमन्दम् अलक्षिते क्वाभिनिरोढमूलं मङ्गेष्विवानन्दधुमङ्गुरन्तं स्वामिन् प्रतीताहृदयेन धन्याः त्वध्यानचन्द्रोदयवर्धमानम् अमान्तमानन्दवयोधिमन्तः पयोभिरश्नाम्बरिवाहयन्ती स्वैरानुभावास्वदीनभावाः समृद्धवीर्यास्वदनुग्रहेण विपस्थितो नाथ तरन्तिमायां वैहारिकीं मोहनविञ्चिकान्ते प्रान्निर्मितासां तपसां विभागात् प्रत्यग्रनिःस्रेयनसं वद मे समेधिशीरं क्षीरंस्तव बाधवद्मे सङ्कल्पचिन्तामनयः प्रणामाः विलुप्तमूर्धन्यलिविक्रमाणां सुरेन्द्रचूडाबलालितानां त्वदङ्घ्रिराजीवरदः कराणां भूयान्प्रसादो महिनाथ भूयाद परिस्फुरन् वरचित्रभानु प्रकाशनिर्धृतमोऽनुसङ्गां पदत्वे वरिजिन्महेन्तः प्रभोचरादीवविभातसन्ध्या वत् किं करालं करणोजिदानां द्वये वगल्वान्तरवालितानां मञ्जुप्रणादं मनिनोपुरन्ते मञ्जूषितां वेदगिरां प्रदीमः सञ्चिन्तयामि प्रतिभादशस्थान् सन्धुक्षयन्तं समयः प्रदीपान् विज्ञान्रुमवल्लवाभिमुद्रामधुरङ्करन्ते चित्ते करोमि स्फुरिदाक्षमालं सव्येतरं नाथकरं त्वदीयं दानां कृतोदन्तललालदानां लीलाघटीयन्तमिव प्रबोधसिन्धोरनुरैः प्रकाशैः प्रवालसङ्घातमिवोद्वहन्तं विभावये देवस पुस्तकन्ते वामं करं दक्षिणमाश्रिदानां तमांसिभिद्वा विशदैः मयूकैः सम्प्रीणयन्तं विदतश्चघोरान् निशामये स्वां नवपुन्दरीगे शरध्वने चन्द्रमिव स्फुरन्तम् दिशंत मे देवदात्दीया दया तरंगाजराक्षाक्षा स्त्रोत्रियुपंसा शरदी सरस्वती संस्ृतकामु विशेष विर्षधेशुना विदग्धगोष्ठी समरांगण जिगीशतो कविदिन् के जिह्वाग्र सिंहासनम्युपेजा त्वां चिन्तयन्त्वं न यदां ब्रवन्नः त्वां मघृणं शब्दमयैवम्ना स्वामिन् समाजेषु समेधिषीया स्वच्छन्दवादाहववक्रूरः नानाविधानामगेकलानां न चापि तीर्थेषु कृतावतारः ध्रुवन्तवानाथ परिग्रहायाः नवं नवं पात्रमिदं दयायाः कम्पनीयान्यपनीतिभेदैः अलङ्कृषीरन् हृदयं मदीयं शङ्काकलङ्कः भगमोज्ज्वलानि तत्त्वानि संयन्ति तव प्रसादात् व्याख्यां मुद्राङ्करसरजितैः पुस्तकं शङ्खचक्रे विभिन्नस्फटिकरुचिरे पुण्डरीके निषन्नः अम्लानश्रीरमृदविशदैः अंशविप्लावजन्मा आविर्भूयातनघमहिमा मानसे वागधीशः व्याख्यां मुद्रां गरसरसिजैः पुस्तकं शङ्खचक्रे बिभ्रभृन्नस्फटिकरुधिरे पुन्दरीके निषन्नः अम्भ्रानश्रीरमृतविशदे अंश विह्लावयन्मा आविर्भूयातनघमहिमा मानसे वागधीशः वागद्धसिद्धयेतोः पटदहयग्रीवसंस्तुतिं भक्त्या कवितार्किककैसरिणा वेङ्कटनाथेन विरचिता मेदां कवितार्किकसिंहाय कल्याणगुणशालिनी श्रीमते वेङ्कटेशाय केदान्तगुरवे नमः ज्ञानानन्दमयं देवं निर्मलस्फटिकाः कृतिम् आधारं सर्वविद्यानां भयग्रीवमुप दिशन्तु मे देव तदा त्वदीयाः दयातरङ्गानुजराः कटाक्षाः स्तोत्रे सुपुंसामृदं चरन्ति सरस्वतीं संश्रितगामधेनुं अभङ्कुरकुलादानस्थूलवक्षत्वमीयुषे तुङ्गाय महदे तस्मै तुरङ्गाय मुखे नमः व्याख्यां मुद्लां गरधरजैः पुस्तकं शङ्खचक्रे बिभ्रभृन्नस्फटिकरुचिरे पुण्डरीके निषन्नः अम्भानश्रीरमृतविहदेः अंशुभिह्लावजन्मा आविर्भूयादनथमहिमा मानसेवागदीशः अस्मद्गुरुभ्यो नमः